Hare Krishna, dear devotees. I welcome all of you on behalf of ISKCON Mangalore to this Shloka recitation program. So, on the auspicious day of this Vijaya Ekadashi, we are going to recite the entire 700 shlokas. So, it's very auspicious to recite Bhagavad Gita shlokas on this Ekadashi day with the association of devotees. I would request all the devotees, please stay muted and follow the reciter. At the end of each chapter, all of us will recite Hare Krishna Mahamantra twice and continue to the next chapter. Now let us start with the prayer. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Ajnanatimirandasya Jnananjanashalakaya Chakshurunmilitam Yena Tasmai Shri Gurave Namaha. Shri Chaitanya Manobhishtam Sthapitam Yena Bhutale Swayam Rupaha Kada Mahyam Dadati Swapadantikam Vandeham Shri Guru Shri Yuta Padakamalam Shri Gurun Vaishnavamscha Shri Rupam Sagrajatam Sahagana Raghunathanvitam Tam Sajivam Sadvaitam Savadhutam Parijana Sahitam Krishna Chaitanya Devam Shri Radha Krishna Padan Sahagana Lalita Shri Vishakhanvitamscha Nama Om Vishnu Padaya Krishna Prestaya Bhutale Shrimate Bhakti Vedanta Swamin Iti Namine Namaste Saraswate Deve Gauravani Pracharine Nirvishesha Shunyavadi Paschatya Deshatarine Vancha Kalpatarubhyascha Kripa Sindhubhya Evacha Patitanam Pavanebhyo Vaishnavebhyo Namo Namaha Namo Mahavadanyaya Krishna Prema Pradayate Krishnaya Krishna Chaitanya Namne Gauratvishe Namaha He Krishna Karuna Sindhu Dinabandhu Jagatpate
गोपेश गोपिकान्त राधाकान्त नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्त वृंदा। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा। Let us start with the Gita Mahatmya. Atha Gita Mahatmya Gita Shastram Idam Punyam Yaha Pathet Prayatha Puman Vishnu Padam Avapnoti Bhaya Shokadivarjitaha. If one properly follows the instructions of Bhagavad Gita, one can be freed from all the miseries and anxieties of life. One will be freed from all fears in this life, and one's next life will be spiritual. Gita dhyayana shilasya pranayama parasya cha naiva santi hi papani purva janma kritani cha. If one reads Bhagavad Gita very sincerely and with all seriousness, then by the grace of the Lord, the reactions of his past misdeeds will not act upon him. Maline mochanam pumsam jalasnanam dine dine sakrit Gitamrita snanam samsara malanashanam. One may cleanse himself daily by taking a bath in water. But if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, for him the dirt of material life is altogether vanquished. Gita Sugita Kartavya Kim Manni Shastra Vistare Ya Swayam Padmanabhasya Mukha Padmadvinisrita. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it is not possible for them to read all the Vedic literatures. But this is not necessary. This one book, Bhagavad Gita, will suffice because it is the essence of all Vedic literatures, and especially because it is spoken by the Supreme Personality of Godhead. Bharatamrita sarvasvam Vishnur Vaktradvini sritam Gita Gangodakam pitva Punarjanmana vidyate. One who drinks the water of the Ganges attains salvation. So what to speak of one who drinks the nectar of Bhagavad Gita? Bhagavad Gita is the essential nectar of the Mahabharata, and it is spoken by Lord Krishna himself. Sarvopanishado gavo dogdha gopala nandanaha partho vatsaha sudhir bhokta dugdham gitamritam mahat. This Gita Upanishad, Bhagavad Gita, the essence of all the Upanishads, is just like a cow, and Lord Krishna, who is famous as a cowherd boy, is milking this cow. Arjuna is just like a calf, and learned scholars and pure devotees are to drink the nectarian milk of Bhagavad Gita. Ekam Shastram Devaki Putra Geetam Eko Devo Devaki Putra Eva
एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा. Let there be one scripture only, one common scripture for the whole world, Bhagavad Gita. Let there be one God for the whole world, Sri Krishna. Let there be only one hymn, one mantra, one prayer, the chanting of his name. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Let there be one work only, the service of the Supreme Personality of Godhead. Hare Krishna. Let us start with the first chapter. Hare Krishna. Shobha Mataji, can you please start sharing the screen? Sure, Mataji. Is it visible, Mataji? Yes, Mataji. Chapter 1. Hare Krishna. Shanti, can you please unmute? Hare Krishna. Yes. Om Shri Krishna Paramatmane Namaha. Adha Pradhamodhyayah. Arjuna Vishada Yogaha. Dhritarashtra Uvacha. Dharma Kshetre Guru Kshetre. Samaveda Yuyutsavaha. Mamahaf Pandava Chaiva. Kima Kurvada Sanjaya. Sanjaya Uvacha. दृष्ट्वा तु पाण्डवानीगं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं जमूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुधिः युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् बुरुजित्कुन्दिभोजश्च चैप्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेया च सर्व एव महारथाः अस्माकन्तु विशिष्टाये तानि बोधद्विजोत्तम नायः मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्ततैव च अन्ये च बहवः शूराः मदर्त्ये त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं ततस्माकं बलं भीष्माभिरक्षितं पर्याप्तं विदमे देशां बलं भीमाभिरक्षितम् अयनेषु स सर्वेषु यदा वाहमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं गुरुवृत्तपितामहः सिंहनादं विनत्योचै सङ्गं दत्मौ प्रदाभवान् तदसङ्गाच्च पेर्यच्च पनवानकगोमुखाः सहसैवाप्यहन्यन्त ससप्तस्तु मुलोऽभवत् ततस्वेदैर्हयैर्युक्ते महदिस्यन्तने स्थितौ माधवः पाण्डवश्चैव दिव्यौ सङ्गौ प्रदत्मधुः पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः पौण्ड्रं दत्मौ महाशङ्गं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिच्चापराजितः द्रुपदो द्रौपदेया च सर्वसप्रदिवीपते
सौभद्रच्च महाबाहुः संगान् तत्मुक् पृथक् पृथक् शहोषोदार्धराष्ट्राणां हृदयानि व्यतारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अत व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् गभिध्वजः प्रवृत्ते शस्त्रसंवादे धनुरुद्धम्य पाण्डवः ऋषिकेशं तथा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान्निरीशेऽहं योद्धुकामानवस्थितान् कैर्मया सखयोत्तव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेशेऽहं ययेऽत्र समागताः दार्धराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां समहीशिताम् उवाच पार्थ पश्यैतान् समवेदान् गुरूनिधि तत्रात्पत्स्य स्थितान् पार्थ पितॄनद पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा स्वसुरान् स्कृतचैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विसीदन्निदमब्रवीत् अर्जुन उवाच दृष्टवेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपदुच्च शरीरे मे रोमहर्षश्च जायते काण्डीवं संसते हस्तात् वक्षैव परिदह्यते न च शक्नोम्यवस्थातुं प्रमदीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केचव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राजेन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नः राज्यं भोगाशुकानि च तयिमेव स्थिता युक्ते प्राणान् त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुला स्वसुरा पौत्राः श्याला सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि क्नक्तोऽपि मधुसूदन अभित्रैलोक्यराज्यस्य हेतु किं नु मही कृते निहत्य दार्धराष्ट्रान्नः का प्रीतिस्या जनार्दन पापमेवाश्रये तस्मान् हत्वैतानाततायिनः तस्मान्नार्हा वयं हन्तुं दार्धराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः माधव यत्यप्येतेन पश्यन्ति लोभो वहद चेतसः कुलक्षयहृदं दोषं मित्रद्रोहे च पादहं कदन्न ज्ञेयम् अस्माभिः पापदस्मात् निवर्तितुं कुलक्षयहृदं दोषं प्रपच्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृतश्न अधर्मोऽपि भवत्युद अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वाष्णेयः जायते वर्णशङ्करः शङ्करो नरकायैव कुलग्नानां कुलस्य च वदन्ति पितरो ह्येषां लुप्तपिण्डोदः क्रियाः दोषैरेदै कुलग्नानां वर्णशङ्करकारकैः उच्यात्यन्ते जातिधर्माः कुलधर्मा च शाश्वताः उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुम अहो पदं महत्पापं कर्तुं विवस्थिता वयं यत्राज्यसुखलोपेन हन्तुं स्वजनमुद्यताः यदि मामप्रतिहारम् असस्त्रं शस्त्रपाणयः
दार्धराष्ट्रारणे हन्युः तन्मे क्षेमधरं भवेत्। सञ्जय उवाच एवमुक्त्वार्जुन संख्येये रथोपस्थ उपाविशत् विसृज्य सचरं सापं सोऽहसिं संविघ्नमानसः। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः। Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. हरे Krishna हरे Krishna, Hare हरे Hare, कृष्ण Hare हरे Rama, कृष्ण Rama कृष्ण Rama, कृष्ण Hare हरे Hare, हरे Hare हरे Rama, राम Rama राम Rama. हरे हरे। Krishna, requesting all the reciters, please add chapter number to your name. You can rename your name with the chapter number. If you cannot rename, please raise your hand. Yes, Ambika. Hare Krishna, Ambika. हरे कृष्ण Ambika Tel. Okay. Oh. Hare Krishna. Yes, Ambika. Hare Krishna. Yes, start. हरे कृष्णा माताजी। Hare Krishna. Hare Krishna. श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः सांख्ययोगः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदं वाक्यम् उवाच मधुसूदना। श्रीभगवानुवाच कुतत्स्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्ट्यमस्सर्ग्यम् अकीर्तिकरमर्जुन। क्लैब्यम् आस्मगमः पार्था नैतत्त्वय्यापपद्यते। क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठा परन्तप। अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन। इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके। हत्वार्थकामासु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मकतरन्नु गरीयः यद्वा जयेम यदि वा न जयेयुः। यानेव हत्वा न जिजीविषामः तेव स्थिता प्रमुखे धार्तराष्ट्राः। कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः। यश्रेयसा निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम्। न हि प्रपश्यानि ममापनुद्यात् यच्छोकमुच्चोषणमीन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशा परन्तपा न योत्स्या इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तुमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तम् इदं वचः। श्रीभगवानुवाच आशोचान्य न शोचस्त्वं प्रज्ञावाद्वांश्च भाषसे गतासु न गतांसुश्च नानुशोचन्ति पण्डिताः। न त्वेहां जातु नासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा
तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णा सुखदुःखदाः अगमापायिनो नित्याः तांसि तिक्त्वत्स भारत। यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभः समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते। नासतो विद्यते भावः नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्त्यः त्वनयोस्त्वदर्शभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्या न कश्चित् कर्तृमर्हति। अन्तवन्ता इमे देहाः नित्यसोक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्मादुद्यस्व भारत। य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् न्यायं भूत्वा भविता वा न भूयः अजो नित्या शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं य एनामजमव्ययम्। कथं स पुरुषः पार्थ कं घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णानि नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापः न शोषयति मारुतः आश्चेद्योऽयमदाह्योऽयम् आक्लेदोषोऽप्य एव च नित्यः सर्वगतः शृणु नित्यः सर्वगतस्थाणुः अचलोऽयं सनातना अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते। तस्मादेवं विदित्यैनं नानुशोचितुमर्हसि। अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्मामृतस्य च तस्मादापरिहार्येऽर्थे न त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तानि ददान्येव तत्र का परिदेवना। आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्यः आश्चर्यवच्चैतमन्यः शृणोति श्रुत्वापेन्यं वेद न चैव कश्चित्। देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। स्वधर्ममपि चावेक्षा न विकम्पितुमर्हसि। धर्माद्धीयद्धाश्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारामपावृतं सुखिनः क्षत्रिया पार्था लभन्ते युद्धमीदृशम्। अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भावितस्य च कीर्ति मरणादितिरच्यते। भयाद्राणादुपरतं मस्यन्ते त्वां महारथाः तेषां च त्वं बहुमतः भूत्वा यस्यासि लाघवम् अवाच्यवादंश्च बहून् वदिष्यन्ति तवाहिताः
निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि सर्गं जित्वा वा भोक्ष्यसे महीम् तस्माद्युत्तिष्ठ कौन्तेया युद्धाय कृतनिश्चया सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ तथो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि येषा तोभिहिता सांख्ये बुद्धिर्योगो द्विमा शृणु बुद्ध्या युक्तो यया पार्था कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धि एकेहा कुरु नन्दना बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनम् यामिमां पुष्टितां वाचं प्रवदन्त्या विपिष्टितः वेदवादारता पार्था नान्यादस्तीति वादिनः कामात्मना स्वर्गपराः जन्म कर्म फलप्रदां क्रिया विशेष बहुलां भोगैश्वर्य गतिं प्रति भोगैश्वर्य प्रसक्तानां त्रयापहृत चेतसां व्यवसायात्मिका बुद्धि समाधौ न विधीयते त्रैगुण्या विषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्यस्तः निर्योगक्षेम आत्मवान् यावनर्था उदापाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्याविजानतः कर्मण्यो वाधिकारस्ते मां फलेषु कदाचन मा ते सांज्ञोऽस्त्वकर्म मा कर्म फल हेतुर्भो मा ते संगोऽस्त्य कर्मणि योगस्थ्या कुरु कर्माणि संगं त्यक्ता धनञ्जया सिद्ध्या सिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगा धनञ्जया बुद्ध्यो शरणमन्निच्छा कृपणा फल हेतवः बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्माद्योगाय यज्युस्व योगकर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्ता मनीषिणः जन्मबन्धा विनिर्मुक्ताः पदं गच्छन्त नामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितिरश्यति तदा गन्तांसि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधानवचला बुद्धि तथा योगामवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधि किं प्रभापेतः किमासीत व्रजेत किम् श्रीभगवानुवाच प्रजाहाति यदा कामान् सर्वान् पार्था मनोगतान् आत्मन्येवात्मना तुष्टा स्थितप्रज्ञस्तद्योच्युते दुःखेष्वनुद्विग्गमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितिधीर्मानिरुच्यते यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कर्माङ्गानीव सर्वशः इन्द्रियाणीन्द्रियानर्थेभ्यः तस्या प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेया पुरुषस्य विपश्चितः इन्द्रियाणि प्रमादीनि हरन्तु प्रसभं मनः
तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानीन्द्रियैश्वरन् आत्मवश्यैर्विधेयात्मा प्रसादामधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्ना चेतसो ह्याशु बुद्धिपर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्ति अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चिरतां यन्मनोनु विधीयते तदस्याहरति प्राज्ञां वायुर्नावमिमांभसि तस्माद्यस्य महाबाहो निर्गृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः अपूर्यमाणमचलप्रतिष्ठं समुद्रमापा प्रविशन्ति यद्वत् तद्वात् कामायं प्रविश्यन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमाश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एष ब्राह्मी स्थितिः पार्था नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। हरे कृष्णा हरे हरे कृष्णा हरे कृष्णा हरे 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 राम हरे राम हरे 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 राम राम हरे हरे राम हरे हरे राम हरे राम। Sandhya P, please unmute. हरे कृष्ण माता जी। हरे कृष्ण। अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच जायसे चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनाम् न कर्माणमनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यासनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु निष्ठत्त कर्मकृत् कार्यते ह्यवशः कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् आसक्तः स विशस्यते। नियतं कुरु कर्म त्वं
कर्मजायो ह्य कर्मणः शरीर यत्रापि च तेन प्रसिद्धेद कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गसमाचर सह यज्ञ प्रजा सृष्ट्वा पुरोवाच प्रजापति अनेन प्रसविष्यद्वम् एष ओस्तिष्ठ कामधुक् देवान् भावयतानेन ते देवा भावयन्तु वा परस्परं भावयन्तः श्रेयपरम वाप्स्यता इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविता तैर्दन्तान प्रदायैभ्य यो भुक्तेस्तेन एव सः यज्ञाशिष्टाशिना सन्तः मुच्यन्ते सर्वकिल्बिषै भुञ्जते ते त्वगं पापः ये पञ्चातात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्न सम्भवः यज्ञात् भवति पर्जन्य यज्ञकर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्मराक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति यः अगायुरिन्द्रया रामः मोघं पार्थ स जीवति यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मनैव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्था न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्त सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् अस्तिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठा तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थस्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि हेयं न वर्तेयं जातु कर्मण्यतन्द्रितं मम वर्तानुवर्तन्ते मनुष्या पार्थ सर्वशः उत्सिदेयुरिमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्तास्याम् उपहन्यामि मा प्रजा सक्त कर्मण्य विद्वांसः यथा कुर्वन्ति भारत कुर्याद् विद्वांसस्तथा सक्ता चकीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदं जनेयत् अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तसमाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्काराविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तुं महाबाहो गुणकर्मा विभागयो गुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृते गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृत्सविदो मन्दान् कृत्सविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यास्यादात्मचेतसा निरार्षिर्निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः एतदभ्यसूयन्तं नानुतिष्ठन्ति मे मतम् सर्वज्ञानाविमूढास्तान् विद्धि नष्टान् चेतसा सदृशं चेष्टते स्वस्य प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहं किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत् तौ हस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेया परो धर्म भयावः
अर्जुन उवाच अत केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेय बलादीव नियोजितः। श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भव महाशनो महापाप्मा विद्येनामिह वैरिणम् धूमेन व्रियते वह्निः यथादर्शो मलेन च यतोल्बेनावृतो गर्भात् तथा तेदेन मावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेणानलेन च इन्द्रियाणि मनोबुद्धिम् अस्याधिष्ठानमुच्यते एतैर्विमोहत्येष्य ज्ञानमावृत्य देहिनम् तस्मात् त्वामिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्नानं प्रजहिहेनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम्। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। हरे कृष्णा हरे हरे कृष्णा कृष्णा हरे हरे कृष्णा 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 हरे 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 राम हरे कृष्णा हरे कृष्णा हरे राम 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 हरे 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 राम हरे हरे कृष्णा हरे हरे राम हरे राम हरे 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 कृष्णा यस विजय नानु हरे कृष्ण माताजी। हरे कृष्णा ओम श्री परमात्मने नमः। ओम नमो भगवते वासुदेवाय। अथ चतुर्थोऽध्यायः ज्ञानयोगः। श्री भगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवसान्मनवे प्राह मनुरिष्वागवे अब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महदा योगो नष्ट परन्दवा स एवायं मया ते योग प्रोक्त पुरादनः भक्तोऽसि मे सखा चेति रहस्यं हेददुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वदाः कथमेतत् विजानीयां त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे विदितानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेद परन्तप अजोऽपि सन्नव्यात्मा भूतानाम् ईश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाप्म्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेति तत्त्वतः त्वक्ता देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतराग भयक्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागता ये यदा मा प्रपद्यन्ते तांस्तदैव भजाम्यहं मम वर्मानुवर्तन्ते मनुष्य पार्थ सर्वशः कांक्षन्त कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययम्
न मां कर्माणि लिभ्यन्ति न मे कर्मबले स्पृहा इति मां यो अभिजानाति कर्मभिः स बध्यते एवं नात्वा कृतं कर्म पूर्वैरविमुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वे पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यत्नाता मोक्षस्य शुभात् कर्मणो हि बोद्धव्यं बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्य कर्मया पश्येत अकर्मणि च कर्मयः स बुद्धिमान् मनुष्येषु स युक्तकृत्न कर्मकृत् यस्य सर्वे समारम्भा कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणां तमाहु पण्डितं बुधा दोक्ता कर्म बलां संगं नित्यतृप्तो निराश्रयः कर्मण्ये अभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन् नाप्नोति किल्बिषम् इदर्चलाभा सन्तुष्टो द्वन्द्वातीतो विमत्सरा समसिद्धावसिद्धौ च कृत्वा विन निबध्यते गतसङ्गस्य मुक्तस्य नानावस्थितचेतसः यज्ञयाचरते कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविर्ब्रह्माग्नो ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना दैवमेवापरे यज्ञं योगिना पर्युपासते ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्यति श्रोत्रादीन् इन्द्रियाण्यन्ये संयमग्निषु जुह्यति शब्दादीन् विषयानन्य इन्द्रियग्निषु जुह्यति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयम योगाग्नो जुह्यति ज्ञानदीभिदे द्रव्ययज्ञास्तपो यज्ञ योगयज्ञास्तथा परे स्वाध्याय यज्ञाय यज्ञाश्च यदतः संसितवृताः अपाने जुह्यति प्राणं प्राणे पानं तथा परे प्राणापानागतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहारा प्राणान् प्राणेषु जुह्यति सर्वेऽप्येते यज्ञविदो यज्ञश्विदः कल्मषाः यज्ञशिष्टामृता भुजो यान्ति ब्रह्म सनातनं न्यायं लोकोऽस्य यज्ञस्य कुतोऽन्य कुरु सत्तमा एवं बहुविधा यज्ञ विदधा ब्रह्मणो मुखे कर्मजान् विदितान् सर्वान् एवं ज्ञाता विमोक्ष्यसे श्रेयान् द्रव्यमयात् यज्ञात् ज्ञानयज्ञ परन्दवा सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेशन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञाता न पुनर्मोहम् एवं यास्यसि पाण्डवा येने भूतान्यशेषेण द्रश्यस्यात्मन्यतो मयि अभिषेदस्ति पापेभ्यो सर्वेभ्यो पापकृत्तमाः सर्वं ज्ञानप्लवमेव विजिनं सन्दरिष्यसि यथेदांसि संविग्धोऽग्निर्भस्मसात् कुरुदर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तदा न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते तल्स्वयं योग संसिद्धा कालेनात्मनि विन्दति श्रद्धवान् लभते ज्ञानं तत्परसंयदेन्द्रियाः ज्ञानं लब्ध्वा परां शान्तिम् अधिरेणाधिगच्छति अज्ञश्रद्धदानश्च संशयात्मविनश्यति न्यायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणां ज्ञानसंचिन्न संशयम् आत्मबन्धं न कर्माणि निबध्नन्ति धनञ्जय
तस्मादज्ञानसम्भूतं हृदस्थं ज्ञानिनाशिनात्मनः चित्तैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे ज्ञान योगो नाम अथ चतुर्थोऽध्यायः। हरे कृष्णा हरे कृष्णा हरे कृष्णा हरे कृष्णा हरे राम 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 हरे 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 राम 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 हरे राम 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 हरे राम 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 हरे राम राम। Geeta Subramania. Can you please unmute, please? हरे कृष्ण हरे माताजी। कृष्ण माताजी। Hare Krishna. ओम ओम श्री परमात्मने नमः। अथ पंचमोऽध्यायः कर्म संन्यास योगः। अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यत्रेययोतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्म संन्यासात् कर्मयोगो स विशिष्यते। ज्ञेयस्य नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् विन्दते फलम् यत्साङ्ख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मीषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रामिवाम्भसा। कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वात्मशुद्धये। युक्तकर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। अयुक्तकामकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी। नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः। न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः। अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः
तेषामादित्यवज्ञानं प्रकाशयति तत्परम् तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छत्यन्तपुनरुक्तिं ज्ञाननिर्धूतकल्मषाः विद्या विनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनिशैव स्वपाके च पंडिता समदर्शिनः इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य न उद्विजेत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मवित् ब्रह्मणि स्थितः बाह्यस्पर्शेषु सक्तात्मा विन्द्यत्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखम् अक्षयमश्नुते ये हि संस्पर्शजा भोगा दुःखयोनः एव ते आद्यान्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यः सोढुम् प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः यो अन्तसुख अन्त आरामः तथा अन्तज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मबोधोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयक्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुषैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यान्तरचारिणौ यतेन्द्रियमनोबुद्धिः मुनिर्मोक्षापरायणः विगतेच्छाभयक्रोधो यसदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। हरे हरे कृष्णा हरे कृष्ण हरे राम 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 हरे राम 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 हरे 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 राम हरे राम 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 हरे कृष्ण राम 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 हरे Amita Raval. Hare Krishna, Amita Raval. Can you please unmute? हरे कृष्ण माताजी। Hare Krishna, Hare Krishna. Mataji. ओम नमो भगवते वासुदेवाय। अथ षष्ठोऽध्याय। श्री भगवान् उवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निः न चाक्रियः। यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव। न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन। आरुरुक्षोर्मुने योगं कर्म कारणमुच्यते
योगारूढस्य तस्यैव समः कारणमुच्यते। यदा हीनेन्द्रियार्थेषु न कर्मस्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्ततोच्यते। उद्धरेदात्मन् आत्मानं न आत्मानम् अवसादयेत्। आत्मेव हि आत्मनो बन्धुः आत्मेव रिपुरात्मनः। बन्धुरात्मात्मनस्तस्य येनात्मेवात्मना जितः। अनात्मनस्तु शत्रुत्वे वर्तेतात्मेव शत्रुवत्। जितात्मनः प्रशान्तस्य परमात्मा समाहितः। शीतोष्ण सुखदुःखेषु तथा मानापमानयोः। ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः। युक्त इत्युच्यते योगी समलोष्टास्मकाञ्चनः। सुहृत्मित्रार्युदासीन मध्यस्थदृश्यबन्धुषु साधु स अपि च पापेषु समबुद्धिर्विशिष्यते। योगी युज्यित सततम् आत्मानं रहसि स्थितः। एकाकीयत चित्तात्मा निराशीरपरिग्रहः। शुचो देशे प्रतिष्ठाप्य स्थिरम् आसन आत्मनः। नातिचित्तं नातिनीचं चैलाजिनकुशोत्तरम्। तत्तेकाग्रं मनः कृत्वा यतचितेन्द्रियक्रियः। उपविश्यासने युज्यात् योगम् आत्मविशुद्धये। समं शिरोग्रीवं धारयन्नचलं स्थिरः। सम्प्रेक्ष्य नासिकाग्रं स्वदिशश्चन् अवलोकयन्। प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः। मनः संयम्य मच्चित्तो युक्त आसीत् मत्परः। युज्यन्नेवं सदात्मानं योगी नियतमानसः। शान्तिं निर्वाणं परमां मतः संस्थाम् अधिगच्छति। नात्यश्नतस्तु योगोऽस्ति न चैकान्तम् अनश्नतः। न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन। युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। यदा विनियतं चित्तम् आत्मनि एव तिष्ठते निःस्पृह सर्वकामेभ्यो युक्त इत्युच्यते तदा। यथा दीपो निवातस्थो नेन गते सोपमा स्मृता। योगिनो यत चित्तस्य युज्यतो योगम् आत्मनः। यत्रोपरमते चित्तं निरुद्धं योगसेवया। यत्र चैवात्मन आत्मानं पश्यन् आत्मनि तुष्यति। सुखम् आत्यन्तिकं यत् बुद्धिग्राह्यम् अतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः। यं लब्ध्वा च परं लाभं मन्यते न अधिकं ततः। यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोगं वियोगं योगसंज्ञितम्। स्वनिश्चयेन योक्तव्यो योगो अनिर्विण्णचेतसा। संकल्पप्रभवान् कामं त्यक्त्वा सर्वान् शेषतः। मनसेवेन्द्रियग्रामं विनियम्य समन्ततः। शनैः उपरमेदत् बुद्धया धृतिगृहीतया। आत्मसंस्थं मनः कृत्वा न किञ्चित् अपि चिन्तयेत्। यतो निश्चलति मनश्चञ्चलम् अस्थिरं ततस्ततो नियमेतत् आत्मन्येव वशं नयेत्। प्रशान्तमनसंह्येनं योगिनं सुखम् उत्तमम् उपेति शान्तरजसं ब्रह्मभूतमकल्मषम्। युज्यन्नेवं सदात्मानं योगी विगतकल्मषः। सुखेन ब्रह्मसंस्पर्शम् अत्यन्तं सुखम् अश्नुते।
सर्वभूतस्थम् आत्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजन्ते तत्त्वम् आस्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मोपमेन सर्वत्र समं पश्यति योऽर्जुन दुःखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात्स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमाथि बलवद्दृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवान् उवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंशयत् आत्मना योगो दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्नो वाप्तुमुपायतः अर्जुन उवाच हयति श्रद्धयोपेतो योग उच्चलति मानसः अप्राप्य योग संसिद्धिं काम गतिं कृष्ण गच्छति कश्चिन्नो भयविभ्रष्ट छिन्ना भ्रमैव नश्यति अप्रतिष्ठितो महाबाहो विमूढो भ्रमणः पथि एतन्मे संशयं कृष्ण छेतुर्मर्हस्य शेषतः त्वदन्यः संशयस्यास्य चेत्ता न ह्युपपद्यते श्रीभगवान् उवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृतश्चित्तत् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वतीः समाः शुचीनां श्रीमतां गेहे योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्विदुर्लभतरं लोके जन्म यद ईदृशम् तत्रं तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धो कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवसोऽपि सः जिज्ञासुरपि योगस्य तब्द ब्रह्मति वर्तते प्रयत्नादतम् आनस्तु योगी संसिद्ध किल्बिषः अनेक जन्म संसिद्धि ततो याति परां गतिम् तपस्वी प्रोदिको योगी ज्ञानीभ्योऽपि मतोऽधिकः कर्मेभ्यः साधिको योगी तस्मात् योगी भवार्जुन योगिनामपि सर्वेषां मतगतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे आत्मसंयम योगो नाम षष्ठो अध्यायः हरे कृष्णा हरे कृष्णा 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 हरे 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 राम हरे राम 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 हरे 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 कृष्णा कृष्णा राम हरे हरे राम हरे राम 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 यस धर्मेश्वर प्रभु जी हरे कृष्ण हरे कृष्ण ओम नमो भगवते वासुदेवाय अथ सप्तमोऽध्यायः श्री भगवान् उवाच मय्यासक्तमनः पार्थ योगं युञ्जन् मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तत्शृणु
ज्ञानं तेहं सविज्ञानम् इदं वक्ष्याम्यं शेषतः यत् ज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यम् अवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो अनलो वायुः खं मनो बुद्धिरेव च अहंकार इति यं मे भिन्नां प्रकृतिरष्टधा। अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत्। एतद्योनीनि भूतानि सर्वाणि इत्युपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा। मत्तः परतरं नान्यत् किंचिदस्ति धनंजय मयि सर्वम् इदं प्रोतं सूत्रे मणिगणा इव। रसो अहमप्सु कौन्तेय प्रभास्मि शशि सूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं नृषु। पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी एषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमा मायया अपहतज्ञाना आसुरं भावमाश्रिताः। चतुर्विधा भजन्ते मां जनाः सुकृतिनो अर्जुन आर्तो जिज्ञासुर अर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्त एक भक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थ अहं स च मम प्रियः। उद्धाराः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवा अनुत्तमां गतिम्। बहुनां जन्मनां अन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः। कामैस्तैस्तैर्हतज्ञानाः प्रपद्यन्ते अन्यदेवताः तं तं नियममास्थाय प्रकृत्या निहताः स्वया। यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्या अचलां श्रद्धां तामेव विदधाम्यहम्। स तया श्रद्धया युक्तस्तस्या आराधनमीहते लभते च ततः कामान् मयैव भीतान् हितान्। अन्तवत्तु फलं तेषां तद्भवत्य अल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धय परं भावम् अजानन्तो ममाव्ययमनुत्तमम्। So ready Prabhu can present. I don't know, you are unassigned, I don't know why. It's okay. नाहं प्रकाश सर्वस्य योग माया समावृतः मूढो अयं नाभिजानाति लोको माम् अजमव्ययम्। वेदा अहं समतीतानि वर्तमानानि च अर्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन। इच्छा द्वेष समुत्थेन द्वन्द्व मोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्व मोह निर्मुक्ता भजन्ते मां दृढव्रताः।
जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृष्णम् अध्यात्मं कर्म चाखिलम् साधिभूतम् आदिदैवम् आसादियज्ञं च ये विदु प्रयाण काले अपि च मां ते विदुर्युक्त चेतसः। ओम तत्सदिति श्रीमद् भगवद गीतासु उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्री कृष्णार्जुन संवादे ज्ञान विज्ञान योगो नाम सप्तमो अध्यायः। हरे कृष्णा कृष्ण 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 हरे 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 राम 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 हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे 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 राम राम हरे राम राम हरे हरे राम राम हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम Yes, Sharada Mataji, please unmute. हरे कृष्ण माताजी। हरे कृष्ण। अतः अष्टमोऽध्यायः अक्षर ब्रह्म योगः भगवत्प्राप्ति। अर्जुन उवाच किं तद् ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोऽत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गः कर्मसज्ञितः अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम् अधियज्ञो अहमेवात्र देहे देहभृतां वर अन्तकाले च मावेव स्मरन् मुक्त्वा कळेबरं यः प्रयाति समद्भावं याति नास्त्यस्त्र संशयः यं यं वापि स्मरन् भावं त्यजन्त्यन्ते कळेबरं त्वं तमेमैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च मय्यर्पिता मनो बुद्धिः मामे वैशस्य संशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुशासितारम् अणोरणीयां समनुस्मरेद्यः सर्वस्य दातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसा चलेन भक्त्या युक्तो योगबलेन चैव भ्रूर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विश्यन्ति यतयो वीतरागः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्वादायात्मनः प्राणाम् आस्थितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यचेताः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामपेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मनः संसिद्धिं परां गताम् आब्रह्मा भुवना लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रां तां देहोरात्रविदो जनाः अव्यक्ताद्व्यक्तं सर्वां
प्रभवन्त्यः रागमे प्रात्यागमे पुलीयन्ते तत्रैवाव्यक्तसज्ञके भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्था प्रभवत्यः रागमे परस्तान्तु भावोऽन्यो व्यक्त्यो व्यक्तात् सनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः समानुः परमां गतिम् यं प्राप्य न निवर्तन्ते तद्धामा परम्पमा पुरुषः स परः पार्थ भक्त्या लभ्यत्सनन्यया यस्यान्तस्तानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयातायां तितं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयात गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिः योगी प्राप्य निवर्तते शुक्लकृष्णे गतिहेते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैते स्मृति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षर परब्रह्म योगा नाम अष्टमोऽध्यायः हरे हरे कृष्ण कृष्णा हरे कृष्णा हरे हरे राम हरे हरे राम राम हरे राम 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 हरे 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 कृष्ण कृष्ण हरे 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 राम राम हरे राम हरे कृष्ण दिव्य रुक्मिणी देवीदासी प्लीज हरे कृष्ण ओम नमो भगवते वासुदेवाय अथ नवमोऽध्यायः राजविद्या राजगुह्ययोगः श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुगं कर्तुमव्ययम् अश्रद्धदाना पुरुष धर्मस्यास्य परं तप अप्राप्य मां निवर्तन्ते मृत्युसंसारवत्मनि मया तदमिदं सर्वं जगदव्यक्तमूर्तिना मस्तानि सर्वभूतानि न चाहं तेषु अवस्थितः न च मस्तानि भूतानि पश्य मे योगमैश्वरं भूतभृन्न च भूतस्थ ममात्मा भूतभावनः यदाकाशस्थितो नित्यं वायुः सर्वत्र गोमहान् तथा सर्वाणि भूतानि मस्तानि इत्युपधारय सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहं प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृष्णम् अवशं प्रकृते वशात् न च मांस्तानि भूतानि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृति सूयते सचराचरं हेतुनानेव कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरं मोक्षामोक्षकर्माणो मोक्षज्ञानाविचेतसा राक्षसीमास्तुनीं चैव प्रकृतिं मोहिनीं श्रिता महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रितः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं सततं कीर्तयन्तो मां यदन्तश्च दृढव्रतः नमस्यन्तश्च मां नित्ययुक्ता उपासते
ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एतत्त्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं कृदुरहं यज्ञ स्वताहमहमौषधं मन्त्रोऽहमहमैवाज्यम् अहमग्निरहं कुतं पिताहमस्य जगदो माता दाता पितामह वेद्यं पवित्रमोङ्कारं ऋक्साम यजुरेव च गतिर्भर्ता प्रभुत्साक्षी निवास शरणं सुहृद् प्रभव प्रलयस्थानं निदानं बीजमव्ययं तपाम्यहमहं वर्षं निहृणां युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन तैविद्यमां सोम पापूत पाप यज्ञैरिष्ट्वा स्वर्गतिं प्राप्तयन्ते ये पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् तेदं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनुप्रपन्न गदागदं कामकामालभन्ते अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं ये प्यन्यदेवता भक्त यजन्त श्रद्धयान्विता तेऽपि मामेव कौन्तेय यजन्त्यविधि पूर्वकम् अहंसि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्च वन्तिते यान्ति देववृतान् देवान् पितृन्यान्ति पितृव्रतः भूतानि यान्ति भूते च यान्ति. Hare Krishna, little slow. People are not able to follow you. Hare Krishna. अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्च वन्ति ते यान्ति देवव्रतान् देवान् पितृन्यान्ति पितृव्रतः भूतानि यान्ति भूते च यान्ति मद्याजिनोऽपि मां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अस्तामि प्रयदात्मनः यत्करोषि यदस्नासि यज्जुगोषि तदासि सतासि यद् यत्तवस्यसि कौन्तेय तत्कुरुष्व मदर्पणं शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोहं सर्वभूतेषु न मे देष्ट्योऽस्ति न प्रियः न ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अपि चेत् सुदुराचारो भजते मामनन्यभक् साधुरेव समन्तव्य सम्यक् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्त प्रणश्यति मां हि पार्थव्यपाश्रित्य येऽपि स्युपावयोनयः स्त्रियो वैश्यस्तथा शूद्र तेऽपि मां यान्ति परां गति किं पुनर्ब्राह्मणा पुण्य भक्ता राजर्षयोस्ततः अनित्यमसुगं लोकम् इमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्तैवम् आत्मानं मत्परायणः. ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः. हरे कृष्णा हरे राम हरे हरे. Yes, Sudha Balakrishna, please unmute. हरे कृष्ण. दशमोऽध्यायं विभूतिविस्तरयोगं श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वच यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगणा प्रभवं न महर्षया अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामज मनादिं च वेत्ति लोकमहेश्वरम् असमूढ समर्थ्येषु सर्वपापैः प्रमुच्यते. बुद्धिर्ज्ञान
सम्मोह क्षमा सत्यं दमः शमा सुखं दुःखं भवो भावो भयं च भयमेव च अहिंसा समता तुष्टि स्तबोदानं यशो यश भवन्ति भावभूतानां मत्त एव पृथग्विदा महर्षय सप्तपूर्वे चत्वारो मनवस्तदा मद्भावा मनसा जाता येषां लोक इमा प्रजा येदां विभूतियोगं च मम यो वेत्ति तत्त्वतः सोऽविकम्बेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्वितः मच्चित्ता मद्गतप्राणा बोधयन्त परस्परं कथयन्तं च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थ महमज्ञानजं तमा नाशयाम्यात्मभावस्तु ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम् आहुस्त्वामृषयः सर्वे देवर्षिर्नारदस्तदा असितो देवलो व्यास स्वयं चैव ब्रवीषि मे सर्वमेतदृतं मन्ये यन्मां वदसि केशव न हि ते बहवन् व्यक्तिं विदुर्देव न दानवः स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तमा भूतभावन भूतेश देवदेव जगत्पदे वक्तुर्मर्हस्य शेषेण दिव्याख्यात्मविभूतयः याभिर्विभूतिभिर्लोका निमां त्वं व्याप्य तिष्ठसि कथं विद्यामहं योगिन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि बहवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूय कथय पृत्तिर्हि शृणुतो नास्ति मे मृतम् श्रीभगवानुवाच हन्तते कथयिष्यामि दिव्याह्यात्मविभूतयः प्राधान्यद कुरु श्रेष्ठा नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिं च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुर्ज्योतिषां रविरंशुमान् मरीचिर्मरुत्तामस्मि नक्षत्राणामहं शशि देवानां सामवेदोऽस्मि देवानामस्मि वासव इन्द्रियाणां मनञ्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करञ्चास्मि वित्तेषो यक्षरक्षसां वसूनां पावकञ्चास्मि मेरुशिखरिणामहं पुरोदसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्द सरसामस्मि साहरः महर्षीणां भृहुरहं गिरामस्मेकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः
अश्वस्त सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथ सिद्धानां कपिलो मुनिः समश्वानां विद्धि मामृतोद्भवम् ऐरावदं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनुनामस्मि कामधुक् प्रजनाञ्जास्मि कन्दर्प सर्पाणामस्मि वासुकी अनन्दञ्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यम संयमधामहं प्रह्लादञ्जास्मि दैत्यानां कालयतामहं मृगाणां च मृहेन्द्रोऽहं वैनथेयं च पक्षिणां पवतामस्मि रामशस्त्रभृतामहं जषाणां महरञ्जास्मि श्रोत्रसामस्मि चाज्ञवी सखणामादिरन्तं च मद्यं चैवाहमर्जुना विद्यानां वादप्रवदतामहम् अक्षराणामहरोऽस्मि द्वन्द्वसामासिकस्य च अहमेवाक्षयः कालो दाताहं विश्वतोमुखः मृत्यु सर्वहरञ्चाह मुद्भवं च भविष्यतां कीर्ति श्रीवाक् च नारीणां स्मृतिर्मेधा धृतिक्षमां बृहत्साम तथा साम्नां गायत्रीं छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं वृषीणां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यास कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिहीर्षतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदर्हमर्जुना न तदस्ति विना यस्य यन्मां भूतं चराचरं नान्दोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तोद्देशत प्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमद्युर्जितमेव वा तत्तदेववगच्छ त्वं मम तेजोंश सम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टब्राहमिदं कृष्ण मेघांशेन स्थितो जहत् ॐ इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतिविस्तरयोगो नाम दशमोऽध्यायः। हरे हरे कृष्णा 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 हरे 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 राम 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 कृष्णा हरे कृष्णा राम हरे हरे शांतला माताजी हरे कृष्ण माताजी हरे कृष्ण। ओम श्री कृष्ण परमात्मने नमः। अथ एकादशोऽध्यायः विश्वरूप दर्शन योगः। अर्जुन उवाच
मदनुग्रहाय परमं गुह्यमध्यात्मसंहितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम। भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया त्वत्तः कमलपत्राक्ष महात्मामपि चाव्ययम्। एवमेतद्यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तमा। मन्यसे यदि तच्छक्यं मया दृष्टमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात् आत्मनामव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोथा सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च। पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्याश्वर्ष्याणि भारत। इहैकस्थं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यच्छान्यद्द्रष्टुमिच्छसि। न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्। अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम्। दिवि सूर्यसहस्रस्य भवेद्युगपदस्थिता यदि भाः सदृशी सा स्याद् भासस्तस्य महात्मनः। तत्रैकस्थं जगत्कृत्स्नं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा। ततः स विस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वानुरागांश्च दिव्यान् अनेकबाहोदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपम् नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपा। किरीटिनं गदिनं चक्रिणं च तेजो राशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्षं समन्तात् दीप्तनर्लार्कद्युतमप्रमेयम्। त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानम् त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे। अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि त्वां दीप्तिहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम्। द्याव्या पृथिव्योरिदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मान्। अमीहि त्वां सुरसङ्घा विशन्ति केचिद्भीताः प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः।
रुद्रादित्या वसवो ये च साध्याः विश्वेश्विनौ मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्घाः वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरपादं बहूदरं बहुदंष्ट्राकराळं दृष्ट्वा लोकाः प्रव्यथितास्तथाहम् नभस्पृशं दीप्तमनेकवर्णं व्यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वा प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो दंष्ट्वा कराळानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्घैः भीष्मो द्रोणः सूतपुत्रस्तथासौ सहस्मदीयैरपि योधमुखैः वक्त्राणि ते त्वरमाण विशन्ति दंष्ट्राकराळानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीराः विशन्ति वक्त्राण्यभिविज्ज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गाः विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लेलीह्यसे ग्रसमानाः समन्तात् लोकान् समग्रान् वदनैर्ज्वलद्भिः तेजोभिरापूर्य जगत्समग्रं भासस्तवोग्राः प्रतपन्ति विष्णो आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे ये व्यवस्थिताः प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम् मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया हतांस्त्वं जहिमा विधिष्ठाः युद्धस्य चेतासि रणे सपत्नान् संजय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतः प्रणम्य अर्जुन उवाच स्थाने हृषिकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्युते च रक्षांसि भीतानि दिशो द्रवन्ति
सर्वे नमस्यन्ति च सिद्धसङ्घाः कस्माच्च तेन नमेरन्महात्मान् गरीयसे ब्रह्मणोऽप्यादिकर्ते अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानम् वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमोऽस्तेऽस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तधाथ पृष्ठस्तस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्छापहासार्थमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोऽथवाप्यच्युत तत्समक्षं तत्क्षामये त्वामहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न तत्त्वसमोऽस्त्रुभ्यधिकः कुतोऽन्यो लोकोत्रयेऽप्यप्रतिमप्रभावा तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीढ्यम् पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि देव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां दृष्ट्यमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन दृष्टपूर्वम् न वेदयज्ञाध्ययनैर्न दानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्य अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीरा मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमिद्मग्नमेदम् व्यपेतभिः प्रीतमानः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः श्रीभगवानुवाच
सुदुदर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन न चेज्यया शक्य एवं विधो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्याया शक्यः अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कन्मत्परमो मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपसन्दर्शनयोगो नाम एकादशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम राम हरे हरे कृष्ण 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 हरे हरे राम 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 हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 Yes, Mangalam Mataji. हरे कृष्ण ओम नमो भगवते वासुदेवाय ओम अदत्वादश्लोक्यायः भक्ति योगः अर्जुनोवाच एवं सततयुक्ता ये भक्ता स्वां पर्युपासते ये चापि अक्षरम् अव्यक्तं तेषां के योगवित्तमाः श्री भगवान् उवाच मय्या अवेस्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया पर्योपेतास ते मे युक्ततमा मदः ये त्व अक्षरम् अनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र कम् अचिन्त्यं च कूटस्थम् अचलं ध्रुवम् सम्नीयम् इन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः कलेक्षो दिक्कत्ररस तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि कदिर्दुःखं देहवत् प्रवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां दयान्त उपासते तेषां समुत्तरदा मृत्युसंसारसागरात् भवामिन् चिरात् पार्थ मय्या वेशितचेतसां मय्येव मन आदत्स्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अद ऊर्ध्वं न संशयः अद चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामि चाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मदकर्म परमो भव मत्तर्थम् अभिकर्माणि कुर्वन् सिद्धिम् अवाप्स्यसि अदेदप्यस्तोऽसि कर्तुं मद्योगम् आश्रितः सर्वकर्म बलत्यागं ततः कुरु यदात्मवान् श्रेयो हि ज्ञानम् अभ्यास ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्म बलत्यागस्य त्यागात् शान्तिः अनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रेय करुणा एव च निर्ममो निरहंकारः समदुःखसुखक्षमी संतुष्टः सततं योगी यदात्मा दृढनिश्चयः मय्य अर्पितमनो बुद्धिर्यो मद्भक्तः समे प्रियः यस्मान्नोत् विजते लोको लोकान्नोत् विजते सयः हर्षमर्षभ्योगवेगैर्मुक्तो यः च मे प्रियः अनपेक्षः सुसिद्धक्ष उदासीनो गदव्यतः सर्वारंभ परित्यागी यो मद्भक्तः समे प्रियः यो न हृष्यस्ति न द्वेष्टि न शोचति न कांक्षति शुभाशुभ परित्यागी भक्तिमान ये च मे प्रियः समस्रो च मित्रे च तथा
पमानयोगो शीतोष्णसुखदुःखेषु समगसङ्गविवर्जितम् तुल्यानिन्दास्तु निर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमधिर्भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतम् इदं यथोक्तं पर्युपासते श्रद्धाना मत्परमा भक्तास्ते देव मे प्रियः। ओम तत्सदिति श्री भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्णार्जुन संवादे भक्ति योगो नाम द्वादशोऽध्यायः। हरे हरे कृष्णा कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे राम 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 हरे कृष्णा हरे राम हरे राम राम हरे हरे। सुलोचना, प्लीज अनम्यूट। हरे कृष्ण माताजी। अथ त्रयोदशोऽध्यायः क्षेत्र विभाग योगः। अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद्वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्वि सर्वक्षेत्रेषु भारत। क्षेत्रज्ञयो ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यादृक् च यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदश्चैव हेतुमद्भिर्विनिश्चितैः। महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः। इच्छा द्वेषः सुखं दुःखं सङ्गचेतना धृतिः एतत्क्षेत्रं समासेन सविकारमुदाहृतम्। अमानित्वं मदम्बित्वम् अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् असक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चान्यन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरर्तिर्जनसंसदि अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा ज्ञेयं यत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तनासदुच्यते सर्वतः पाणिपादं ततः सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभश्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वादविज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभद्र च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्तये तद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विकारां च गुणाश्चैव विद्ये प्रकृतिसम्भवान् कार्यकारणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतेस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य
सदा सद्यो निजन्मसु उपद्रष्टानुमन्ता च भर्त्रा भोक्ता महेश्वरः परमामेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन च परे अन्ये त्वेवमजानन्तः श्रुत्वा येभ्य उपासते तेऽपि चातितरन्त्येव मृत्यो श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावर जङ्गमं क्षेत्रक्षेत्रज्ञ संयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यस्त्व विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हिनस्त्यात्मनात्मानं ततो याति परां गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति ततात्मानं अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्तमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वान् त्रीन् गुणान् पत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं संस्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रक्षेत्राज्ञयोरेवम् अंतरं ज्ञान चक्षुषा भूत प्रकृति मोक्षं च ये विदुर्यान्ति ते परम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्र क्षेत्रज्ञ विभाग योगो नाम त्रयोदशोऽध्याय हरे कृष्णा हरे कृष्णा हरे कृष्णा हरे राम हरे राम हरे हरे राम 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 हरे हरे राम राम हरे हरे कृष्ण कृष्ण हरे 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 राम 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 हरे हरे राम राम हरे ललिता कन्नन अनम्यूट ललिता कन्नन हरे कृष्णा हरे कृष्ण ओम श्री परमात्मने नमः अथ चतुर्दशोऽध्यायः श्री भगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यतन्ति च मम यो निर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिर् अहं बीजप्रदपिता सत्त्वं रजस्तम इति गुणा प्रकृति संभवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानग रजो रागात्मकं विद्धि तृष्णा संगसमुद्भवम् तन्निबध्नाति कौन्तेय कर्म संगेन देहिनम् तमस्तज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालयस्य निद्राभिस्तन्निबध्नाति भारत सत्त्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजः सत्त्वं तमश्चैव तमसत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात्
विवृद्धं सत्त्वमित्युत लोभ प्रवृत्तिरारम्भ कर्मणामशमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृत्ते तु प्रलयं याति देहभृत् तदोत्तमविदां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वा सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्तथा अगो गच्छन्ति तामसाः नान्यं गुणेभ्य कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽभिगच्छति गुणानेतान्यतीत्य त्रीन् देहि देह समुद्भवान् जन्म मृत्यु जरा दुःखैर्विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गै स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् त्रीन् गुणान् अतिवर्तते श्रीभगवानुवाच प्रकाशञ्च प्रवृत्तिञ्च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्या न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्क्ते समदुःखसुखस्वस्थः समलोष्टाश्म काञ्चनः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्य तुल्यो मित्रारिपक्षयोः सर्वारम्भ परित्यागी गुणातीत स उच्यते मां च यो व्याभिचारेण भक्ति योगेन सेवते सगुणान् समतीत्यैतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य व्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभाग योगो नाम चतुर्दशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्णा हरे कृष्णा हरे राम हरे कृष्ण। हरे कृष्णा सुमंत प्रभु जी। हरे कृष्ण माता जी। हरे ओम नमो भगवते वासुदेवाय। श्री भगवानुवाच ऊर्ध्वामूल अधशाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत् अधश्चोर्ध्वं प्रसुतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रबालः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्यैह ततोपलभ्यते नान्तो न चार्दिन्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा तत्पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ते भूयः तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवृत्ति प्रसुता पुराणी निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामः द्वन्द्वैर्विमुक्ता सुखदुःखसञ्जय गच्छन्त्यमूढः पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा नानिवर्तन्ते तद्धामा परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठ इन्द्रियाणि प्रकृतिस्थानि कर्षति
शरीरं यदवाप्नोति यच्च पुत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोतं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तो प्रकृतात्मानो नैनं पश्यन्त चेतसः यदादित्यागतं तेजो जगद्भासयते किलं यश्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् घामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि औषधि सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचामन्यं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमापोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम् ध्वामिमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्तव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेव असम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नग एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ओम तत्सत इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योग प्राप्ति योगो नाम पंचदशोऽध्यायः। हरे कृष्णा कृष्ण हरे कृष्णा कृष्ण कृष्ण हरे हरे राम हरे कृष्ण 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 हरे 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 राम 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 हरे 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 राम हरे राम हरे कृष्ण पुष्पा P, please raise your hand. I am not able to. Pushpam, right? I don't know. Hare Krishna. Okay. दैवासुर संपत् विभाग योगम दैवासुर संपत् नमो भगवते वासुदेवाय ज्ञान योग व्यवस्थिति I am here, Mataji. I don't know who's reciting. Please raise your hand. Have you raised your hand? Okay. Pushpam. Yes, unmute. Pushpam, right? Your name? Pushpa P you have given. I don't know whether it is same Pushpa. Hare Krishna. Hare Krishna, please unmute Pushpam. Can you please unmute? Yeah, you are the one, right? We have asked you to, the chapter is allotted to you, right? Okay, Mataji. Okay. Hare Krishna, Mataji. Om Namo Bhagavate Vasudevaya. Atha Sodasodhyaya hai. Devasura Sambat Yoga hai. Sri Bhagavan Uvacha. Abhayam Satpasam Suddhir. Jnana Yoga Vyavastidhi. Danam Dhamasya Yajnasya. Swadhyayastava Arjavam. Ahimsa Sadyam Makrotash. Dhyaga Shantiravaishunam. Dhyabhudeshvaloluktam. Madhvam Harirachapalam. Tejas Samatrudi Shausham. Adroho Nadimanita. Bhavanti Sampadam Daivim. Abhajadasya Bharata. Dambo Darbo Pimanascha. Krodha Parushya Evacha. Ajnanam Sabhijadasya. Partha Sambadam Aushuram. Daivim Sambatri Mochaya. Nibandashura Mata. Mahashusha Sambadam Daivim. Abhijadoshi Pandava. Asatyam Abradishtam Te. Jagatashuranishwaram. Avarashpara Sambhudam. Kim Anyat Kama Haitukam.
एतां दृष्टिम् अवप्सप्य नष्टात्मनो लब्बुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगदोहिता कामम् आश्रित्य दुष्पूरम् दम्भमानं मदान्विताः मोहात् गृहीत्वा शत्रान् प्रवर्तन्ते सा शिव्रतः सिद्धाम् अप्रिमेयं च प्रलयान्तम् उपाश्रिताः कामो बभोग परमा एतावत् स्थिति निश्चिताः आशा पाशा सदैर्बद्धा कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदम् अद्य मया लब्धम् इमं प्राप्यसे मनोरथम् इदम् अस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतशत्रु हनिष्येषा परन्नपि ईश्वरोऽहम् अहं भोगी सिद्धोऽहं बलवान् शुगी पाठ्यो विजनवान् अस्मि योस्थिति शत्रुषो मया यस्ये दास्यामि मोदिष्य नित्यज्ञान विमोहिताः अनेक सिद्ध विप्रान्त मोहजाल समावृताः प्रसक्ता कामभोगेषु वदन्ति नरकेषु सौ आत्मसम्भाविता स्तप्ता धनमानं मदान्विताः यजन्ते नाम यज्ञस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं Hare Krishna. Hare Krishna Mataji. You left 2-3 shlokas in between. Please check and read properly. Okay. Okay. Idam Atyamaya. Yeah. That is Mataji. The before one actually. Shobha Mataji, which one she left us? 14. This one, no? 14, 15. Which one? 7-8 Mataji. Beginning. Beginning. Okay, okay. Now, okay, no problem. Yes, continue now. Continue. Can I continue, Mataji? Continue. Atma Sambhavita Stapta Danamanam Madanvita Yajande Nama Yajnaste Dambena Vidipurvakam Ahankaram Balam Darbam Kamam Krodam Cha Samshrita Mam Atma Paradeheshu Paratvishanto Pyashruyaka Tanaham Tishita Kruran Samsareshu Naradaman Shipam Yajastam Ashubhan Ashurishpeva Yonishu Ashurim Yonima Panna Muda Janmani Mam Aprayaiva Kaundeya Tadoyantyada Mam Gadim Trividam Narakashetam Dwaram Nashasam Atmanah Kama Krodastada Lopas Tasmat Yedatrayam Dietet Eter Vimukta Kaundeya Tamudvare Stribirnaraha Asaratyatmana Shreyas Tadoyadi Param Gadim Ya Sastra Vidim Usturja Vartade Kamakaradaha Nasa Siddhim Avapnodi Nasukam na Param Gadim Tasmat Sastram Pramanam Te Karya Karya Vyavastidau Nyatva Sastra Vidanoktam Karma Kartum Iharkashi Yidi Sri Bhagavad Gita Suvanisatsu Brahma Vidyayam Yoga Sastre Sri Krishna Arjuna Sambade Deva Asura Sambat Vyabhaka Yoga Hare Krishna. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare Krishna, Hare Rama, Rama Rama, Hare Hare, Hare Rama, Hare Rama, Rama Hare Hare. Hare Hare, Hare Rama, Hare Hare Rama, Hare Rama, Rama Rama, Hare Hare.
Yes, Sumana Prasad. Please unmute. Hare Krishna, Sumana Prasad, please unmute. Yeah. Hare Krishna Mataji. Hare Krishna. Please start, Mataji. Hare Krishna Mataji. Ah. Shraddhatraya Vibhaga Yoga. Arjuna Uvacha. Ye Shastra Vidhi Musrajya Yajante Shraddhayanvitaha Tesham Nishtatu Ka Krishna Sattva Rajastamaha. Shri Bhagavan Uvacha. Trividha Bhavati Shraddha Dehinam Sa Swabhavaja Satviki Rajasi Chaiva Tamasi Cheti Tam Shrinu. Sattvanurupa sarvasya Shraddha Bhavati Bharata Shraddha Mayoyam Purusho Yo Yachraddha Sa Eva Saha Yajante Satvika Devan Yaksha Rakshamsi Rajasaha Pretan Bhuta Ganamshchanye Yajante Tamasa Janaha Ashastra Vihitam Goram Tapyante Ye Tapojanaha Dambhahankara Sanyuktaha Kamaraga Balanvitaha Karshayantah Sharirastam Bhutagramamachetasaha Mam Chaivantha Sharirastam Tan Vidyasura Aharastapi Sarvasya Trivido Bhavati Priyaha Yajnastapastata Danam Tesham Vedamimam Shrano Ayu Sattva Balarogya Sukha Priti Vivardanaha Rasyaha Snigdaha Stira Hridya Aharaha Satvika Priyaha Katvam Lavana Tyushna Tikshna Ruksha Vidahinaha Ahara Raja Sasyeshta Dukkha Shoka Maya Pradaha Yatayamam Gatarasam Puti Paryushitam Chayat Uchishtamapi Chamedyam Bhojanam Tamasa Priyam Afalakamshi Biryajno Vididrashto Ya Ijjate Yashtavyame Veti Manaha Samadaya Sasatvikaha Abhisandaya Tufalam Dambartamapi Chaivayat Ijjate Bharata Shrestha Tamyajam Viddirajasam Vidihinamasrishtanam Mantrahinamadakshinam Shraddha Virahitam Yajnam Tamasam Parichakshate Devadvija Guru Prajna Pujanam Shauchamarjavam Brahmacharya Mahimsa cha Shariram Tapa Uchyate Anudvegakaram Vakyam Satyam Priyahitam Chayat Swadhyayabhyasanam Chaiva Vangmayam Tapa Uchyate Mana Prasadaha Saumyatvam Maunamatma Vinigraha Bhava Samshuddhirityetat Tapo Manasamuchyate Shraddhaya Paraya Taptam Tapastatrividam Naraihi Afalakankshi Viryuktaihi Satvikam Parichakshate Satkaramana Pujartam Tapodambena Chaivayat Kriyate Tadiha Proktam Rajasam Chalamadruvam Mudagrahenatmano Yat Pidaya Kriyate Tapaha Parasyotshadanartam Va Tattama Samudahritam Datavyamiti Yaddanam Diyatenupakarinne Deshe Kale Cha Patre Cha Taddanam Satvikam Smritam Yattu Pratyupakarartam Phalamuddishya Va Punaha Diyate Cha Pariklishtam Taddanam Rajasam Smritam Adesha Kale Yaddanam Apatrebhyascha Diyate Asatkritamavajnatam Tattamasamudahritam Om Tatsaditi Nirdesho Brahmanastri Vidaha Smrutaha Brahmanastena Vedascha Yajnascha Vihitaha Pura Tasmadomyatudahritya Yajnadana Taphakriyaha Pravartante Vidanoktaha Satatam Brahmavadinam Tadityena Bisandaya Phalam Yajna Taphakriyaha Dana Kriyascha Vividaha Kriyante Mokshakankshibhihi Sadbhave Sadhu Bhave Cha Sadityetat Prayujyate Prashaste Karmani Tata Satchabdaha Partayujyate
यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभागयोगो नाम सप्तदशोऽध्यायः। हरे कृष्णा हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे राम कृष्ण हरे कृष्ण हरे हरे राम हरे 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 कृष्ण हरे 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 राम राम हरे राम हरे कृष्णा। हरे कृष्णा शशिकला। Hare Krishna Shashikala Ramurthy, please unmute. Can you please unmute? Shashikala Ramurthy, please unmute ಮಾಡಿ. Hare Krishna. Hare Krishna Shashikala Ramurthy, can you please unmute? Yes, Hare Krishna. Reena Mataji, can you please recite whole chapter? She is not unmuting. Hello, Hare Krishna Mataji. Sorry. Start ಮಾಡಿ. श्री कृष्ण परब्रह्मणे नमः। अथ अष्टादशोऽध्यायः। अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणाम्। एतान्यपि तु कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् सकृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत्कर्म यतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव स त्यागः सात्विको मतः। न द्वेष्ट्य कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः। न हि देहभृता शक्यं त्यक्त्वा कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते। अनिष्टमिष्टं मिश्रं च
त्रिविधं कर्मणं फलं भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथग्विधं विविधाश्च पृथक् चेष्टाः दैवं चैवात्र पञ्चमम् शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तुयः पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथा वच्चुनुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकं पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम् यत्तु कृष्णवदेकस्मिन् कार्ये सक्तमहैतुकम् अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतम् नियतं सङ्गरहितं अरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासां तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनपेक्ष च पौरुषं मोहदाराभ्यते कर्म यत्तामसमुच्यते मुक्तसङ्गो नहं वादी धृत्युत्साहं समन्वितः सिद्ध्यः सिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते रागी कर्मफलप्रेप्सुः लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्राकृतः स्तब्धः शठो नैष्कृतिकोलसः विषादि दीर्घः सूत्री च कर्ता तामस उच्यते बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धि सा स्वार्थ सात्विकी यया धर्ममधर्मं च कार्यं च कार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रिया क्रियाः योगेन व्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु धर्म कामार्थान् धृत्या धारयतेऽर्जुन प्रसंगेन फलाकांक्षी धृतिः सा पार्थ राजसी यया स्वप्नं भयं शोकं
विषादं मदमेव च न विमुञ्चन्ति सदुर्मेधाः धृतिः सा पार्थ तामसी सुखं त्रिविधानिं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति यतदग्रे विषमिव परिणामे मृतोपमम् तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम् विषयेन्द्रिय संयोगात् यतदग्रे मृतोपमम् परिणामे विषमिव तत्सुखं राजसं स्मृतम्। हरे कृष्ण माताजी। नेक्स्ट ಹೇಳ್ತಾರೆ ಮಾತಾಜಿ। ಹರೇ ಕೃಷ್ಣ ರೀನಾ ಕಂಟಿನ್ಯೂ ಮಾಡಿ। ಹರೇ ಕೃಷ್ಣ ಹರೇ ಕೃಷ್ಣ ಕಂಟಿನ್ಯೂ ಮಾಡಿ ರೀನಾ, ಅನ್ಮಿಟ್ ಮಾಡಿ। ಜ್ಞಾನುಬಂಧೇ ಚ ಸುಖಂ ಮೋಹನಮಾತ್ಮನಃ ನಿದ್ರಾಲಸ್ಯ ಪ್ರಮಾದೋತ್ತಂ ತತ್ತಾಮಸಮುದಾವೃತಂ ನ ತದಸ್ತಿ ಪೃಥ್ವೀಂ ದಿವಿ ದೇವೇಷು ವಾ ಪುನಃ ಸತ್ವಂ ಪ್ರಕೃತಿಜೈರ್ಮುಕ್ತಂ ಯದೇಭಿಃ ಸ್ಯಾತ್ ತ್ರಿಭಿರ್ಗುಣೈಃ ಬ್ರಾಹ್ಮಣ ಕ್ಷತ್ರಿಯ ವಿಷಾಂ ಶೂದ್ರಾಣಾಂ ಚ ಪರಂತಪ ಕರ್ಮಾಣಿ ರೀನಾ ಪ್ಲೀಸ್ ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ। ಅನ್ಮ್ಯೂಟ್ ಆಗಿದ್ದೀನಿ ಮಾತಾಜಿ। ಹಾ ಓಕೆ, ನಿಮ್ ಕನೆಕ್ಷನ್ ಪ್ರಾಬ್ಲಮ್ ಇದೆ ಅನ್ಸುತ್ತೆ, ನಿಮ್ಮ ಮನೇಲಿ ಮ್ಯೂಟ್ ತೋರಿಸ್ತಾ ಇದೆ। ಓಕೆ ಕಂಟಿನ್ಯೂ ಮಾಡಿ। ಕೇಳಿಸ್ತಾ ಇಲ್ವಾ ಮಾತಾಜಿ? ಕೇಳಿಸ್ತಾ ಇದೆ, ಏನ್ ಬಿಟ್ಟು ಸ್ಟಾಪ್ ಆಯ್ತು, ಈಗ ಕಂಟಿನ್ಯೂ ಮಾಡಿ। ಓಕೆ ಮಾತಾಜಿ। ಶಮೋದಮಸ್ತಪಃ ಶೌಚಂ ಶಾಂತಿರಾರ್ಜವಮೇವ ಚ ಜ್ಞಾನಂ ವಿಜ್ಞಾನಂ ಸ್ವಭಾವಜಂ ಕೃಷಿ ಗೋರಕ್ಷ್ಯ ವಾಣಿಜ್ಯಂ ವೈಶ್ಯಕರ್ಮ ಸ್ವಭಾವಜಂ ಪರಿಚರ್ಯಾತ್ಮಕಂ ಕರ್ಮ ಶೂದ್ರಸ್ಯಾಪಿ ಸ್ವಭಾವಜಂ ಸ್ವೆ ಸ್ವೆ ಕರ್ಮಣ್ಯಭಿರತಃ ಸಂಸಿದ್ಧಿಂ ಲಭತೆ ನರಃ ಸ್ವಕರ್ಮ ನಿರತಃ ಸಿದ್ಧಿಂ ಯಥಾ ವಿಂದತಿ ತಚ್ಛೃಣು। ಹರೇ ಕೃಷ್ಣ ರೀನಾ ಅವರೇ, ಕನೆಕ್ಷನ್ ಪ್ರಾಬ್ಲಮ್ ಇದೆಯಾ ನಿಮ್ದು? ಕೇಳ್ತಾ ಇಲ್ಲ ಏನನು? ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ ರೀನಾ। ಮಾತಾಜಿ ಅನ್ಮ್ಯೂಟ್ ಎಲ್ಲ ಇದೀನಿ ಮಾತಾಜಿ ನಾನು। ಇಲ್ಲಿ ಮ್ಯೂಟ್ ತೋರಿಸ್ತಾ ಇದೆ। ಓಕೆ ಓಕೆ ಓಕೆ, ನಿಮ್ ಕನೆಕ್ಷನ್ ಪ್ರಾಬ್ಲಮ್ ಇದೆ। ಓಕೆ ಕಂಟಿನ್ಯೂ ಕಂಟಿನ್ಯೂ। ಓಕೆ ಯತಃ ಪ್ರವೃತ್ತಿರ್ಭೂತಾನಾಂ ಯೇನ ಸರ್ವಮಿದಂ ತತಂ ಸ್ವಕರ್ಮಣಾ ತಮಭ್ಯರ್ಚ್ಯ ಸಿದ್ಧಿಂ ವಿಂದತಿ ಮಾನವಃ ಶ್ರೇಯಾನ್ ಸ್ವಧರ್ಮೋ ವಿಗುಣಃ ಪರಧರ್ಮಾತ್ ಸ್ವನುಷ್ಠಿತಾತ್ ಸ್ವಭಾವನಿಯತಂ ಕರ್ಮ ಕುರ್ವನ್ನಾಪ್ನೋತಿ ಕಿಲ್ಬಿಷಂ ಸಹಜಂ ಕರ್ಮ ಕೌಂತೇಯ ಸದೋಷಮಪಿ ನ ತ್ಯಜೇತ್ ಸರ್ವಾರಂಭಾ ಹಿ ದೋಷೇಣ ಧೂಮೇನಾಗ್ನಿರಿವಾವೃತಾಃ ಅಸಕ್ತ ಬುದ್ಧಿಃ ಸರ್ವತ್ರ ಜಿತಾತ್ಮಾ ವಿಗತ ಸ್ಪೃಹಃ ನೈಷ್ಕರ್ಮ್ಯ ಸಿದ್ಧಿಂ ಪರಮಾಂ ಸನ್ಯಾಸೇನಾಧಿಗಚ್ಚತಿ ಸಿದ್ಧಿಂ ಪ್ರಾಪ್ತೋ ಯಥಾ ಬ್ರಹ್ಮ ತಥಾಪ್ನೋತಿ ನಿಬೋಧ ಮೇ ಸಮಾಸೇನೈವ ಕೌಂತೇಯ ನಿಷ್ಠಾ ಜ್ಞಾನಸ್ಯ ಯಾ ಪರಾ ಬುದ್ಧ್ಯಾ ವಿಶುದ್ಧಯಾ ಯುಕ್ತೋ ಧೃತ್ಯಾತ್ಮಾನಂ ನಿಯಮ್ಯ ಚ ಶಬ್ದಾದೀನ್ ವಿಷಯಾನ್ ತ್ಯಕ್ತ್ವಾ ರಾಗದ್ವೇಷೌ ಯುಧಸ್ಯ ಚ ವಿವಕ್ತ ಸೇವಿಲಗ್ವಾಶಿ ಯತವಾ ಕಾಯ ಮಾನಸಃ ಧ್ಯಾನ ಯೋಗ ಪರೋ ನಿತ್ಯಂ ವೈರಾಗ್ಯಂ ಸಮುಪಾಶ್ರಿತಃ ಅಹಂಕಾರಂ ಬಲಂ ದರ್ಪಂ ಕಾಮಂ ಕ್ರೋಧಂ ಪರಿಗ್ರಹಂ ವಿಮುಚ್ಯ ನಿರ್ಮಮಃ ಶಾಂತೋ ಬ್ರಹ್ಮ ಭೂಯಾಯ ಕಲ್ಪತೆ ಬ್ರಹ್ಮಭೂತಃ ಪ್ರಸನ್ನಾತ್ಮಾ ನ ಶೋಚತಿ ನ ಕಾಂಕ್ಷತಿ ಸಮಃ ಸರ್ವೇಷು ಭೂತೇಷು ಮದ್ಭಕ್ತಿಂ ಲಭತೆ ಪರಾಂ ಭಕ್ತ್ಯಾ ಮಾಮಭಿಜಾನಾತಿ ಯಾವಾನ್ಯಶ್ಚಾಸ್ಮಿ ತತ್ವತಃ ತತೋ ಮಾಂ ತತ್ವತೋ ಜ್ಞಾತ್ವಾ ವಿಶತೆ ತದನಂತರಂ ಸರ್ವಕರ್ಮಾಣ್ಯಪಿ ಸದಾ ಕುರ್ವಾಣೋ ಮದ್ವ್ಯಪಾಶಯಃ
मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत्त्वमहङ्कारात् न श्रोष्यसि विनक्ष्यसि यदहङ्कारमाश्रित्य न योत्स्यायिति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्याद् गुह्यतरं मया विमृश्येतदशेषेण यत्तेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न च शुश्रूषवे वाच्यं न च मां यो अभ्यसूयति या इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैश्यत्य संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि अद्येष्यते चाया इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धवाननसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणाम् कच्चिदेच्छ्रुतं पार्था त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धा तत्त्वत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिमश्रौषम् अद्भुतं रोमहर्षणं व्यासप्रसादाच्युतवान् एतद्गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयं राजन् संसृत्य संवादमिममद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संसृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम ओम माताजी 3 ಸತಿ ಹೇಳ ಮಾತಾಜಿ ಇದು ಯತ್ರ ಯೋಗೇಶ್ವರ ಇಲ್ಲ ಕನ್ಕ್ಲೂಡ್ ಮಾಡಿ ಪರವಾಗಿಲ್ಲ ಓಂ ತತ್ಸ ಇತಿ ಶ್ರೀಮದ್ಭಗವದ್ಗೀತಾಸು ಉಪನಿಷತ್ಸು ಬ್ರಹ್ಮ ವಿದ್ಯಾಯಾಂ ಯೋಗಶಾಸ್ತ್ರೇ ಶ್ರೀಕೃಷ್ಣಾರ್ಜುನ ಸಂವಾದೆ ಮೋಕ್ಷ ಸನ್ಯಾಸ ಯೋಗೋ ನಾಮ ಅಷ್ಟದಶೋಧ್ಯಾಯಃ हरे कृष्णा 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 हरे हरे राम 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 हरे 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 राम राम हरे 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 राम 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 हरे राम हरे राम हरे हरे कृष्ण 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 हरे हरे राम हरे राम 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 हरे हरे Hare Krishna, dear devotees. On behalf of ISKCON Mangaluru, I would like to sincerely thank all the reciters for their time and effort, and also all the devotees for joining us to make this program a great success. We are grateful for the continued support each of you have displayed and appreciate your generous contributions for our noble cause. You may contribute through the link shared in the chat box. Hare Krishna. Thank you so much. And those who wants to recite
the shlokas for next Ekadashi, that is on January 13th. You can leave your phone number, your name, chapter number, and phone number. Based on the availability, we will contact you. It's not confirmed. Once you give here, it's not confirmed. Confirmation, we will send you the message. Okay, you can send the chapter number, your name, and the phone number is very important so that we can confirm you. Hare Krishna. Thank you so much. Hare Krishna. I am sending the link here for the donation. Yeah. Hare Krishna.